संस्कृत ईपीजी पाठशालायां भवतां सर्वेषां स्वागतं। मम नाम रमेश कुमार पाण्डेयः। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य कुलपतिः। अद्य अस्मिन् पाठे वयं काव्यात्मनो ध्वनितत्त्वस्य पारम्पर्यम् अधिकृत्य चर्चां कुर्मः। अत्र पाठ्यांशविषयाः ये भविष्यन्ति तेषु सूरिभिः कथितः इत्यस्य स्फुटीकरणं, लावण्यादि रूढशब्दप्रयोगे ध्वनिर्न भवति इत्यादयः विषयाः सन्ति। तत्र मुख्यतः ये विषयाः अस्मिन् पाठे भविष्यन्ति तेषु प्रथमं प्रस्तावना, अनन्तरं सूरिभिः कथितः इत्यस्य स्फुटीकरणं, ध्वनेर्भेदौ अविवक्षितवाच्यौ विवक्षितान्यपरवाच्यस्य, पुनः भाक्तवादस्य खण्डनं, ततः परं लावण्यादि रूढशब्दप्रयोगे ध्वनिर्न भवति, ध्वनौ शब्दः स्खलित गतिर्न भवति, ध्वनिभेदस्य उपलक्षणत्वस्वीकारे ध्वनिसिद्धान्तस्य पुष्टिरेव भवति, ध्वनिसिद्धान्ताधारविमर्शः। इमे विषयाः मुख्यतः प्रतिपादनीयाः सन्ति। तेषु आदौ प्रस्तावना प्रस्तूयते। ध्वन्यालोकस्य प्रथमोद्योतस्य त्रयोदश्यां कारिकायां ध्वनिस्वरूपं प्रतिपादितं। तत्र व्यङ्क्तः काव्यविशेषः सद्ध्वनिरिति सूरिभिः कथितः इति कथितम्। अत्र सूरिभिः इति पदस्य वृत्तौ अर्थः स्फुटीकृतः। प्रथमे हि विद्वांसो वैयाकरणाः यथा ते श्रूयमाणेषु पदेषु ध्वनिरिति व्यवहरन्ति तथैव स्फोटवादसिद्धान्तमाधारीकृत्य व्यञ्जकत्वसाम्यात् ध्वनिकृता काव्यविशेषस्य ध्वनिरिति संज्ञा कृता। यथोक्तं मम्मटेनापि ततस्तन्मतानुसारिभिः न्यग्भावितवाच्य व्यङ्ग्य व्यञ्जनक्षमस्य शब्दार्थयुगलस्य ध्वनिरिति व्यवहारः कृतः। अस्मिन् पाठे प्रथमकारिकायाम् उक्तस्य भाक्तमाहुस्तमन्ये इत्यस्यापि विवेचनं लक्षणावादखण्डनदिशा कृतमस्ति। काव्यात्मनो ध्वनितत्त्वस्य पारम्पर्यं। प्रथमायां कारिकायां काव्यस्यात्मा ध्वनिरिति बुधैर्यः स्माम्नातपूर्वः, पुनश्च त्रयोदश्यां व्यङ्क्तः काव्यविशेषः सद्ध्वनिरिति सूरिभिः कथितः। प्रथमकारिकायाः वृत्तौ बुधैः काव्यतत्त्वविद्भिः ध्वनिरिति संज्ञितः, किन्तु त्रयोदश्याः वृत्तौ तु सूरिभिः कथितः इति विद्वदुपज्ञेयमुक्तिः न तु यथा कथञ्चित् प्रतिपद्यते। प्रथमे हि विद्वांसो वैयाकरणाः व्याकरणमूलत्वात् सर्वविद्यानां ते च श्रूयमाणेषु ध्वनिरिति व्यवहरन्ति, तथैवान्यैः तन्मतानुसारिभिः सूरिभिः काव्यतत्त्वार्थदर्शिभिः वाच्यवाचकसम्मिश्रः शब्दात्मा काव्यमिति व्यपदेश्यो व्यञ्जकत्वसाम्यात् ध्वनिरित्युक्तः। अर्थात् वैयाकरणैः अर्थप्रतिपादितत्वात् प्रधानभूतस्य स्फोटस्य व्यञ्जकः शब्दः ध्वनिरित्युक्तः। तथैव काव्यमर्मज्ञैरपि प्राधान्येन व्यङ्ग्यार्थस्य व्यञ्जकं शब्दरूपं काव्यमपि ध्वनिरित्युक्तम् इति। ध्वनेर्जीवनं व्यञ्जन आनन्दवर्धनो व्यञ्जनाव्यापारं स्वीकरोति। अस्य व्यापारस्य अस्तित्वम् आनन्दवर्धनात् प्राक् द्रष्टुं शक्यते। यथोक्तं नाट्यशास्त्रे भरतेन काव्यार्थसंश्रितैः विभावानुभावव्यञ्जितैः 51 भावैः अभिनिष्पद्यन्ते रसाः, नानाभावाभिनयव्यञ्जितान् वागङ्गसत्त्वोपेतान् स्थायी भावान् आस्वादयन्ति सुमनसः। एवं स्पष्टरूपेण व्यञ्जितशब्दः नाट्यशास्त्रे प्रयुक्तः। स्फुटति अर्थः यस्मात् स स्फोटः। स्फोटवादिनो वैयाकरणाः। वैयाकरणा हि प्रथमे मुख्याः विद्वांसः, यतो व्याकरणं सर्वविद्यानां मूलभूतं। ते श्रूयमाणेषु वर्णेषु श्रवणेन्द्रियगोचरीक्रियमाणान् स्फोटकाभिव्यञ्जकान् ध्वनिरिति व्यवहरन्ति। तथा हि प्रतीतपदार्थको
लोके ध्वनिः शब्दः इत्युच्यते। एवं तर्हि स्फोटः शब्दो ध्वनिः शब्दगुणः इति महाभाष्यं। यः संयोग वियोगाभ्यां करणैरुपजन्यते स स्फोटः शब्दजः शब्दो ध्वनिरित्युच्यते बुधैः। एवं वाक्यपदीयकारोऽपि कथयति स स्फोटः शब्दजः शब्दो ध्वनिरित्युच्यते बुधैः। संभवतो अतएव ध्वनिरिति बुधैः समाम्नात पूर्वः इति आनन्दवर्धनो प्रथमकारिकायां पुनश्च इयमेव अंशं प्रकटयन् त्रयोदश्यां कारिकायां सूरिभिः कथितः इति कथयति। काव्यतत्त्वार्थदर्शिभिः इति सूरिभिः इत्यस्य अनुवादं करोति। काव्यतत्त्वार्थदर्शिनः कस्यापि आचार्यस्य काव्यशास्त्रीये ग्रन्थे ध्वनिविषये नेयमवधारणा कुत्रापि प्राप्यते। भामहस्य काव्यालङ्कारे अपोहवादखण्डनपरायां कारिकायां ध्वनिशब्दः प्राप्यते। यदि गौरित्ययं शब्दः कृतार्थोऽन्यनिराकृतौ जनको गविगो बुद्धेर्मृग्यतामपरो ध्वनिः। सामान्यतया अत्र अतद्व्यावृत्तेः खण्डनं विद्यते, किन्तु गौरयम् इति कथने मनुष्ये जाड्यमान्द्यादिप्रतीतिः लक्षणामूलध्वनितः एव भवति। ध्रुवमेव विवक्षानुरूप अवबोधे अर्थसंगतिः भवति। अतो मृग्यताम् अपरो ध्वनिः इत्यादि वाक्यांशो यथासंभवं ध्वनिकारस्य प्रेरकोऽस्ति। एवं भरतनाट्यशास्त्रीयाः विभावानुभावव्यञ्जितैः प्रभृति पंक्तयोः अपि ध्वनिसिद्धान्तप्रेरिकाः सन्ति। एवं ध्वनिविरोधिनां मतानि निरस्य ध्वनिः अस्ति इति प्रमाणीकर्तुं सोदाहरणं तं ध्वनिं प्रस्तौति। अस्ति ध्वनिः स च अविवक्षितवाच्यो विवक्षितान्यपरवाच्यश्चेति द्विविधाः सामान्येन। तत्र आद्यस्य उदाहरणं सुवर्णपुष्पां पृथिवीं चिन्वन्ती पुरुषास्त्रयः शूरश्च कृतविद्यश्च यश्च जानाति सेवितुं। द्वितीयस्यापि शिखरिणी क्वनु नाम कियच्चिरं किमभिधानमसौ अकरोत्तपः सुमुखी येन तवाधरपाटलं दशति बिम्बफलं शुकसावकः। यः शूरः पराक्रमशाली कृतविद्यः अधीतविद्यः यश्च सेवितुं जानाति सेवाकर्मणि दक्षः त्रयः पुरुषाः ते एतादृशाः त्रयः पुरुषाः सुवर्णं धनं पुष्पं यस्या अस्ति तां पृथिवीं चिन्वन्ति पृथिव्यां धनं संगृह्णन्ति। अत्र शूरकृतविद्यसेवकानां प्रकर्षो लक्षणया गम्यते इति लक्षणामूलव्यञ्जनायुतो ध्वनिरयं वाच्यस्य अत्र अविवक्षितत्वात्। द्वितीयं पद्यं विवक्षितान्यपरवाच्यस्य उदाहरणं। हे सुमुखि सुंदरवदने असौ भाग्यशाली शुकशावकः जात्या तुच्छोपि भाग्यरहितोपीति द्योतनाय शावकशब्दः। क्वा कुत्र कस्मिन् शिखरिणि पर्वते कियच्चिरं कियन्तं कालं यावत् किमभिधानं किं नामकं तपः तपस्याम् अकरोत् येन हेतुना तवाधरवत्पाटलं पाटलवर्णं बिम्बाफलं कुदुर् इति भाषायां कथ्यते। पक्वे सति रक्तवर्णम् अधरवच्चाकारयुक्तं भवति तद् बिम्बफलं दशति आस्वादयति। अत्र नायिकानुरागिणः गुप्तस्वाभिप्रायकथनवैदग्ध्या चाटुविरचनात्मकं व्यङ्ग्यम् इति अभिधामूलव्यञ्जनायुतोऽयं ध्वनिः वाच्यस्यान्यपरत्वेन विवक्षितत्वात्। वाच्यादपि चमत्कारकारी व्यङ्ग्यार्थो ध्वनिर्भवति। भाक्तमाहुस्तमन्ने इति संकेतः प्रथमकारिकायां कृतः। अस्य भाक्तवादस्य खण्डनम् उपक्रमते। यद्यपि उक्तं भक्तिः ध्वनिरिति तत्प्रतिसमाधीयते। भक्त्या बिभर्ति नैकत्वं रूपभेदादयं ध्वनिः। अयम् उक्तप्रकारो ध्वनिर्भक्त्या नैकत्वं बिभर्ति भिन्नरूपत्वात्। वाच्यव्यतिरिक्तस्य अर्थस्य वाचवाचकाभ्यां तात्पर्येण प्रकाशनं यत्र व्यङ्ग्यप्राधान्ये सध्वनिः। उपचारमात्रं तु भक्तिः
अयं पूर्वोक्तलक्षणो ध्वनिः यत्रार्थः शब्दो वा इत्यादिना प्रतिपादितः लक्षणया एकत्वम् एकरूपतां न बिभर्ति न धारयति भिन्नरूपत्वात्। यत्र काव्ये वाच्यवाचकौ वाच्यव्यतिरिक्तस्य अर्थस्य प्रयोजनत्वेन द्योतनं कुरुतः तत्प्रयोजनरूपव्यङ्ग्यप्रधानं काव्यं ध्वनिर्भवति। भक्तिर्लक्षणा तु पुनः उपचारमात्रं भवति। अत्यन्तं विषकलितयोः पदार्थयोः सादृश्यातिशयमहिम्ना भेदप्रतीतिस्थगनमात्रम् उपचारः। उपचारशब्दो लक्षणसामान्यवाचकः न तु केवलसादृश्यमूलगौणलक्षणावाचकः। मा चैतत्स्यात् भक्तिर्लक्षणं ध्वनेः इत्याह। अतिव्याप्तेरथाव्याप्तेर्न चासौ लक्ष्यते तया नैव भक्त्या ध्वनिर्लक्ष्यते। कथम्? अतिव्याप्तेः अव्याप्तेश्च तत्रातिव्याप्तिः ध्वनिव्यतिरिक्तेऽपि विषये भक्तेः संभवात्। यत्र हि व्यङ्ग्यकृतं महत्सौष्ठवं नास्ति तत्रापि उपचरितशब्दवृत्त्या प्रसिद्ध्यनुरोधप्रवर्तितव्यवहाराः कवयो दृश्यन्ते। यथा परिम्लानं पीनस्तनजघनसङ्कादुभयतः तनोर्मध्यस्यान्तः परिमिलनमप्राप्य हरितम् इदं व्यस्तन्यासं श्लथभुजलताक्षेपवलनैः कृशाङ्ग्याः सन्तापं वदति विसिनीपत्रशयनं। पीनस्य स्तनजघनस्य सङ्गात् सम्पर्कात् उभयतः स्थानद्वयेपि परिम्लानमतिमृदितं तथा तनोर्मध्यस्य क्षीणकटिप्रदेशस्य अन्तर्मध्ये परिमीलनं संसर्गम् अप्राप्य हरितं हरितवर्णमेव स्थितं। तथा च श्लथयोर्भुजलतयोराक्षेपेण इतस्ततो बलनानि लुण्ठनानि तैः व्यस्तो विपर्यस्तो न्यासो रचना यस्य तदिदं विषणीपत्रशयनं कृशाङ्ग्याः तन्वङ्ग्याः सन्तापं विरहज्वरजनितं तप्तं वदति। अत्र वदति पदम् अचेतनस्य व्यक्तवागुच्चारणसामर्थ्यविरहात् बाधितमुख्यार्थः सन् सूचकत्वं लक्षयति। प्रयोजनं च स्फुटीकरणप्रतिपत्तिः। तत् स्फुटीकरणरूपं प्रयोजनं यदि स्वशब्देनोच्येत किमाचारुत्वं स्यात्। व्यङ्ग्यतया वर्णने वा किं चारुत्वम् अधिकं जातं। व्यङ्ग्यकृते अनन्यसाध्ये चारुत्वे एव हि ध्वनिर्भवति नान्यथा। यथा वक्षति स्वयं ध्वनिकारः उक्त्यन्तरेणाशक्यं यच्चारुत्वं प्रकाशयन् शब्दो व्यञ्जकतां बिभ्रत् ध्वन्युक्तेर्विषयी भवेत्। एवम् अन्यान्यपि त्रीणि उदाहरणानि दत्तानि जैर्लक्षणायां ध्वनेरन्तर्भावो निराकृतः। सर्वेषु उदाहरणेषु प्रयोजनवती लक्षणैव प्रयुक्ता, किन्तु अत्र व्यङ्ग्यरूपस्य प्रयोजनस्यपेक्षया प्रयोजने चारुता नास्ति, अतो ध्वनित्वं नास्ति। अत्र कारणं प्रतिपादयन् पञ्चदशीं कारिकां प्रस्तौति ध्वनिकारः। यतो हि अन्या उक्तिः वचनम् उक्त्यन्तरं शब्दान्तरं तेन प्रकाशयितुम् अशक्यं। यच्चारुत्वं चमत्कारः तत् प्रकाशयन् शब्दो व्यञ्जकतां बिभ्रत् व्यञ्जकः सन् ध्वनिः इत्युक्तेः व्यपदेशस्य विषयी भवेत्। ध्वनिशब्दभाक् भवति इत्तात्पर्यम्। व्यञ्जकेन प्रतिपादिते अर्थे यादृशश्चमत्कारैः वाचकेन लाक्षणिकेन वा प्रतिपादिते तस्मिन्नेवार्थे न तादृक्चमत्कारः इत्याशयः। ये लावण्यादिशब्दाः हृद्यत्वाद्यर्थे रूढाः सन्ति तेऽपि काव्ये प्रयुक्ताः सन्तो ध्वनिविषयाः न भवन्ति। अतएवोच्यते रूढा ये विषयेऽन्यत्र शब्दाः स्वविषयादपि लावण्याद्याः प्रयुक्तास्ते न भवन्ति पदं ध्वनेः। रूढा ये विषयेऽन्यत्र शब्दाः स्वविषयादपि लावण्याद्याः प्रयुक्तास्ते न भवन्ति पदं ध्वनेः। तेषु च उपचरितशब्दवृत्तिः अस्तीति। तथाविधे च विषये क्वचित् सम्भवन्नपि ध्वनिव्यवहारः प्रकारान्तरेण प्रवर्तते, न तथाविधशब्दमुखेन।
लावण्यादिषु ये शब्दाः स्वविषयात् स्वमुख्यात् अर्थात् अन्यत्र अर्थे रूढाः प्रतिपादकत्वेन स्थिताः रूढत्वादेव प्रयोजनसान्निध्यापेक्षारहिताः ते काव्येषु प्रयुक्ताः अपि ध्वनेः पदं न भवन्ति न तेषु ध्वनिव्यवहारः। तेषु लावण्यादिषु निरूढलाक्षणिकेषु शब्देषु च उपचरिता आरोपिता लक्षणावृत्तिस्त्वस्त्येव। यदि क्वचित् तथाविधेषु निरूढलाक्षणिकशब्देषु प्रयुक्तेष्वपि ध्वनिव्यवहारः संभवति तदा स व्यवहारः प्रकारान्तरेण तत्र क्वचित् विभावानुभावादिरूपव्यञ्जकत्वस्य संभवादित्यर्थः, न तु उपचरितलावण्यादिशब्दप्रयोगात्। अपि च मुख्यां वृत्तिं परित्यज्य गुणवृत्त्यार्थदर्शनं यदुद्दिश्य फलं तत्र शब्दो नैव स्खलद्गतिः। तत्र हि चारुत्वातिशय विशिष्ट अर्थप्रकाशनलक्षणे प्रयोजने कर्तव्ये यदि शब्दस्य मुख्यता तदा तस्य प्रयोगे दुष्यतैव स्यात्। न चैवं शब्दप्रयोगप्रयोजनभूतश्च व्यङ्ग्योऽर्थो न लक्षणया प्रतिपाद्यते इति ध्वनिलक्षणयोः वैभिन्ये हेत्वन्तरमत्र प्रतिपादितं। यत् व्यङ्ग्यार्थरूपं फलं शब्दप्रयोगप्रयोजनपरम् अर्थम् उद्दिश्य बोधयितुम् अभिप्रेत्य मुख्यां वृत्तिम् अविधा-व्यापारं परित्यज्य त्यक्त्वा गुणवृत्त्या लक्षणया अर्थस्य अमुख्यस्य दर्शनं बोधः तत्र प्रयोजने बोधनीये स शब्दः स्खलद्गतिः बोधनासमर्थो नैव भवति। तत्र तच्छब्दप्रयोगस्य प्रयोजनं हि चारुत्वातिशयविशिष्टस्यार्थस्य प्रकाशनं। तस्मिन् क्रियमाणे अपि यदि तस्य शब्दस्य अमुख्यता स्यात् गौणता स्यात् तदा तादृशस्य शब्दस्य प्रयोगे एव दुष्टता सदोषता स्यात्, न च तस्य प्रयोगे दुष्टता काचित्। यतः तस्मिन् शब्दोच्चरितमात्रे प्रयोजनरूपः सोऽर्थः नूनमेव सद्यो निर्बाधं प्रतीयते। तस्मात् वाचकत्वाश्रयेणैव गुणवृत्तिर्व्यवस्थिता व्यञ्जकत्वैकमूलस्य ध्वनेः स्याल्लक्षणं कथम्? तस्मात् अन्यो ध्वनिः अन्या गुणवृत्तिश्च लक्षणा न ध्वनिः न च लक्षणायां ध्वनेरन्तर्भावः इति विवेचनस्य उपसंहारो अत्र ध्वनिकारेण प्रस्तुतीकृतः। यतो गुणवृत्तिः लक्षणा वाचकत्वाश्रयेणैव अभिधा-व्यापारम् आश्रित्यैव अभिधायाः पुच्छभूतत्वात् अभिधा-व्यापारान्तरमेव मुख्यार्थबाधादितः व्यवस्थिता। ततो हेतोः व्यञ्जकत्वं व्यञ्जनाव्यापारे एव एकं केवलं मूलं यस्य तादृशस्य ध्वनेः व्यञ्जनाव्यापारम् आश्रित्यैव व्यवस्थितस्य ध्वनिकाव्यप्रकारविशेषस्य कथं लक्षणं स्यात्? अतो भिन्नरूपत्वात् ध्वनिर्भिन्नो गुणवृत्तिश्च भिन्ना इत्यर्थः। कस्यचित् ध्वनिभेदस्य सा तु स्यात् उपलक्षणं, किंच लक्षणेन्यैः कृते चास्य पक्षसंसिद्धिरेव नः। सा पुनर्भक्तिः वक्ष्यमाणप्रभेदमध्यात् अन्यतमस्य भेदस्य यदि नामोपलक्षणतया संभाव्येत, यदि च गुणवृत्त्यैव ध्वनिर्लक्ष्यते इत्युच्यते तदभिधा व्यापारेण तदितरो अलङ्कारवर्गः समग्र एव लक्ष्यते इति। प्रत्येकम् अलङ्काराणां लक्षणकरणवैयर्थप्रसङ्गः। एवं भक्तेर्ध्वनितादात्म्यं लक्षणं निराकृत्य तदुपलक्षणत्वम् एव कथमपि स्वीकरोति ध्वनिकारः। किंच यदि भक्तिर्ध्वनेः उपलक्षणभूता स्वीकृतापि स्यात् तथापि को दोषः? नास्माभिः अपूर्वोन्मीलनं कृतं, पूर्वोन्मीलितमेव सम्यक् निरूपयितुम् इत्यभिप्रायेण आह। अन्यैर्ध्वनिवादिभिः इतरैः भक्तिवादिभिः इत्यर्थः। अस्य ध्वनेर्लक्षणे पूर्वं कृते नः अस्माकं ध्वनिवादिनां पक्षस्य संसिद्धिः सम्यक् सिद्धिर्भवति। ध्वनिसिद्धान्ताधारविमर्शः। ध्वनेः आधारोऽस्ति व्यञ्जना। आनन्दवर्धनेनेयं व्यञ्जना व्यापाररूपेण स्वीकृता।
वस्तुतोऽस्य व्यापारस्य अस्तित्वम् आनन्दवर्धनात् प्राक् प्राप्यते। आचार्यभरतस्य नाट्यशास्त्रकथनानि अस्य पुष्टिं कुर्वन्ति। तद्यथा अष्टौ भावाः स्थायिनः, त्रयस्त्रिंशद्व्यभिचारिणः, अष्टौ सात्विकाः, एते काव्यरसाभिव्यक्तिहेतवः। काव्यार्थसंश्रितैः विभावानुभावव्यञ्जितैः 49 अभिनिष्पद्यन्ते रसाः। नानाभावाभिनयव्यञ्जितान् वागङ्गसत्त्वोपेतान् स्थायिभावान् आस्वादयन्ति सुमनसः। स्पष्टरूपेण उक्तोद्धरणेषु भरतेन व्यञ्जना स्वीकृता। यद्यपि भरतेनात्र व्यञ्जना व्यापाररूपेण न स्वीकृता। एतेन नेदं सिद्ध्यति यत् व्यञ्जनाव्यापारस्य प्रारम्भः आनन्दवर्धनात् प्राक् भवति। आनन्दवर्धनात् प्राक् परियोक्तालङ्कारलक्षणे उद्भटो व्यञ्जनाम् अनुक्त्वा अवगमनशब्दं प्रयुनक्ति। तद्यथा पर्यायोक्तं यदन्येन प्रकारेणाभिधीयते वाच्यवाचकवृत्तिभ्यां भिन्नेनावगमनात्मना। अत्र अवगमशब्दस्यार्थः अनुमानमपि क्रियते, किन्तु अस्यार्थः व्यञ्जनापि भवितुमर्हति। यतो हि व्यञ्जनाकृते अवगमशब्दस्य प्रयोगः आनन्दवर्धनेनापि कृतः। न हि या एव अभिधाशक्तिः सैवागमनशक्तिः। अतएव आनन्दवर्धनो ध्वनिरिति बुधैः यः समाम्नातपूर्वः इत्येवमुक्त्वा वृत्तौ बुधैरिति पदस्य काव्यतत्त्वविद्भिः इति अर्थं प्रतिपादयति। भरताद् वामनं यावत् काव्यतत्त्वचिन्तनं यस्यां दिशि वर्धमानम् आसीत् तत्प्रमेयपक्षमाश्रित्यासीत्, न तु प्रमातृपक्षम्। शरीरं तावदिष्टार्थविवच्छिन्नापदावलीति दण्डिनः कथनेन काव्यं शरीरयुक्तं मनुष्यसदृशम् अभवत्। आनन्दवर्धनात् पूर्ववर्तिचिन्तनं काव्यस्य स्थूलशरीरं, सूक्ष्मशरीरं तथा च शरीरस्य तद्धर्मेषु केन्द्रितं जातम्। अस्मिन् चिन्तने परं तत्त्वं चैतन्यं गभीरतया न गृहीतम्। आनन्दवर्धनदृष्ट्या शब्दः काव्यस्य स्थूलं शरीरं, प्रथमार्थश्च तस्य सूक्ष्मशरीरं, गुणालङ्काराः तस्य धर्माः, तस्य चैतन्यमस्ति प्रतीयमानोऽर्थः। अतो भरताद् वामनं यावत् काव्यचिन्तनं स्थूलवैज्ञानिकं सिद्ध्यति, न तु सूक्ष्मदार्शनिकम्। आनन्दवर्धनेन पूर्वकाव्यचिन्तनधारां परिवर्त्य प्रमातृपक्षस्य आस्वादयितृदिशा समस्तस्य चिन्तनस्य सर्वेक्षणं कृतम्। अस्मिन् सर्वेक्षणे काव्यशरीरदृष्ट्या अलङ्काराः, गुणाश्च प्राप्ताः, अन्तस्तत्त्वदृष्ट्या रसः प्राप्तः, किन्तु विभावानुभावव्यभिचारिसंयोगात् निष्पन्नत्वात् प्रबन्धानपहाय सर्वविधकाव्येषु तस्यान्वितिः सम्भवा नासीत्। अतो ध्वनितत्त्वस्य संयुक्तिकं विवेचनं कृत्वा तस्य प्रस्थापनम् आनन्दवर्धनेन कृतम्। वस्तुध्वनिः, अलङ्कारध्वनिः, रसध्वनिरिति रूपेण ध्वनेः अवस्थितिः प्रतिपादिता। आनन्दवर्धनः प्रतीयमानार्थप्रतीतये व्यञ्जनानामिकां वृत्तिं स्वीकरोति। तां च शब्दनिष्ठाम् अतिरिक्तां शक्तिं घोषयति। स व्याकरणशास्त्रात् ध्वनिशब्दम् अङ्गीकृत्य व्यञ्जनातः प्रतीयमानार्थयुक्तं काव्यं ध्वनिरिति कथयति। ध्वनिकाव्यं तदा भवति यदा वाच्याद् अर्थात् अधिकश्चमत्कारकारी प्रतीयमानार्थो भवति। यथोक्तं मम्मटेन इदमुत्तममतिशयनि व्यङ्गे वाच्याध्वनिर्बुधैः कथितः। एवं आनन्दवर्धनस्य ध्वनिनामकं प्रस्थानं प्रवर्तते। मम्मट विश्वनाथ पंडितराजादयो ध्वनिप्रस्थाने परिगणिताः विशिष्टाः आचार्याः सन्ति। आनन्दवर्धनानन्तरं महिंभट्टप्रभृतयः आचार्याः ध्वनिविरोधिनः सन्ति। मम्मटः आनन्दवर्धनप्रतिपादितध्वनिविरोधस्य समुचितम् उत्तरं दत्त्वा ध्वनिसिद्धान्तस्य स्थिरीकरणे
महान्तं योगदानं कृतवान्। इदानीं विषयसङ्ग्रहः प्रस्तूयते। एवम् आनन्दवर्धनस्य चिन्तनं भारतीयकाव्यशास्त्रे मालायां मध्यमणिसुमेरुरिव पूर्ववर्ति पश्चाद्वर्ति च चिन्तनम् एकस्मिन् सूत्रे ग्रथनाति। अस्मिन् ध्वनिसिद्धान्ते त्रिधा नावीन्यं विद्यते। प्रमातुः अर्थात् ज्ञातुः, आस्वादयितुः अथवा विषयपक्षस्य प्राधान्यम् अतएव प्रतीयमानार्थस्य काव्यात्मत्वं, व्यञ्जनाव्यापारस्य शक्तित्वं, शब्दवाच्यार्थव्यञ्जनाव्यापारप्रतीयमानार्थानां तथा चैतेः युक्तस्य काव्यस्य ध्वनिर्संज्ञा। सारतया वक्तुं शक्यते यत् आनन्दवर्धनस्य तिस्रो नवीनाः स्थापनाः, प्रतीयमानार्थस्य प्राधान्यं, व्यञ्जनायाः शब्दवृत्तित्वं, ध्वनिसंज्ञा च। आनन्दवर्धनः मूलतः काव्यम् एकरूपेणैव पश्यति, तदस्ति ध्वनिकाव्यं। गुणीभूतव्यङ्ग्यध्वनेर्निष्यन्दः यस्मिन् अलङ्कारप्रधानानां सर्वविधकाव्यानां समावेशो भवति। इयं ध्वनेर्हीना अवस्था, किन्तु अस्याम् अवस्थायामपि किमपि वाक्यं काव्यं वक्तुं शक्यते। आनन्दवर्धनदृष्ट्या गुणीभूतव्यङ्ग्यातिरिक्तं तृतीयं न किमपि काव्यं भवति। तदस्ति चेत् अकाव्यमेव, अर्थात् काव्याभासो अथवा काव्यचित्रं। चित्रनामकं काव्यभेदं मम्मटः स्वीकरोति, भेदमिदं न स्वीकरोत्यानन्दवर्धनः। आनन्दवर्धनः काव्यस्य उत्तममध्यमाधमभेदान् न करोति, किन्तु मम्मटः वाच्यचित्र शब्दचित्रभेदेन द्विधा चित्रकाव्यं स्वीकृत्य तद् अवरं कथयति, अथ च काव्यं त्रिधा प्रतिपादयति, उत्तमं, मध्यमम्, अधमं च। पंडितराजेन उत्तमोत्तमोत्तममध्यमाधमेति रूपेण चतुर्धा विभाजनम् अकारि। आनन्दवर्धनो रसं काव्यात्मानं स्वीकरोति, किन्तु रसनिष्पत्तिप्रक्रियां न प्रस्तौति। काव्यशास्त्रे एको युगान्तकारी आचार्यो विद्यते आनन्दवर्धनः इति वक्तुं शक्यते। धन्यवादः।